अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्ठुप्छन्दः संकर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता। नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकम् श्री सांब सदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् आपातालनभस्थलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवागां जपेत्। ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डं व्याप्तदेहा भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालार्कवर्धा कलितशशिकलाश्चण्डकोदण्डहस्ताः त्रेक्षा रुद्राक्षमालाः सुललितवपुषस्याम्भवा मूर्तिभेदाः। रुद्राः श्रीरुद्रसूक्तप्रकटितविभवान् प्रयच्छन्तु सौख्यम्। श्यं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्त्रा च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे शीलं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे रामयश्च मे जीवादुश्च मे दीर्घायुत्वं च मे रवित्रं च मे भयं च मे सुखं च मे शीलं च मे शूषा च मे सुधीरं च मे। ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभुतो दैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या दहिषु शिवतमा शिवं बभूवते धनुः शिवा शरं व्याजातवतया नो रुद्रमुणया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशं तमयाभिशन्ताभिशाकशीः। या विशुङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवां गिरिधरां कुरु पाहि पुंसि।